अकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जयति भुवनानि पश्यन्। ओं विष्णवे नमः। ओं दुर्गायै नमः। महाकाल्यै नमः। ओं महालक्ष्म्यै नमः। ओं महासरस्वत्यै नमः। अद्यतनीयः पाठः वाजसनेयी प्रातिशाख्यस्य सप्तमः अध्यायः। वाक्यान्तरेण उपान्तिमः अध्यायः। लघुकायः अयम् अध्यायः। अस्मिन् 12 सूत्राणि विद्यन्ते। 12 सूत्राणि। अतः अस्य पाठस्य प्रारम्भः भवति। अथावसानानि अवसानानि अथ अवसानानि अथावसानानि। गिनावसानम् इति पाणिनिव्याकरणे पठितम्। अत्र पदावसानानि, पदस्य अवसानं, पदस्य पूर्ति, पदपूर्ति यत्र भवति, पदस्य इति करणस्य आदेशतजः सन्धिः स उच्यते। पदस्य अवसाने पदपाठे, क्रमपाठे, विकृतिपाठे च इति करणेन यत् क्रियते सन्धिः यत्र भवति, कीदृशः सः सन्धिः, कथं तस्य सन्धेः प्रयोगः स्यात् इति यथातथ्येन ज्ञातव्यं भवति। यदि प्रातिशाख्यस्य अध्ययनं न विद्यते तर्हि पदपाठे, क्रमपाठे, विकृतिपाठे च भवति क्लेशः। तथा सम्प्रदायस्य संरक्षणं यथा स्यात्, वेदपाठस्य उच्चारणं यथा सम्यक् भवेत्, पदादिपाठानां संरक्षणं, स्वरूपरक्षणं यथा भवेत्, तत्कृते अस्य अध्यायस्य प्रवृत्तिः। पदावसानानि अधिकृतानि वेदितव्यानि। कंठस्वरम् एकारेण परिगृह्णीयात् प्लुतवर्जम्। कंठस्वरम् एकारेण परिगृह्णीयात् प्लुतवर्जम्। कंठस्वरः अकारः आकारश्च, अकारः आकारश्च। अकुह विसर्जनीयानां कंठः यत् पाणिनिव्याकरणे लघुसिद्धान्तकौमुद्यां पठितम्। तो अकुह विसर्जनीयानां तो अकारः तत्र विद्यते। तो अत्र सूत्रं वदति कंठस्वरं, कंठे भव कंठ्यः, कंठप्रदेशात् यस्य स्वरविशेषस्य उच्चारणं भवति तत्र एकारेण परिगृह्णीयात्। एकारेण इति करणं कृत्वा एकारेण परिग्रहणं तस्य पदस्य भवेत्। प्लुतवर्जम्, अग्रे प्लुतसंज्ञा न स्यात्। प्लुतवर्जं, प्लुतपदं वर्जयित्वा त्यक्त्वा। कंठस्वरम् अकारः आकारश्च, अकारः आकारश्च। यथा गच्छन्तां पञ्च, तो पंच इति पदस्य इति करणेन पंच इति
सूत्रं वदति कण्ठस्थलम् एकारेण पंच इति पंच इति पंचेति पंच पंचेति पंच द्रविणस्योर्विपन्यया विपन्यया आकारः स्वरः कंठस्वरः आकारः विपन्ययेति विपन्यया प्लुतवर्जम् इत्युक्ते किं विवेशा इति विवेशा इति भवति। इवर्णम् ईकारेण परिगृह्णीयात्। इवर्णेन यस्य पदस्य समाप्ति पूर्ति भवति तत्र दीर्घसन्धि यथा पशून् पाहि पशून् पाहीति पाहि पाहि धन इति पाहीति पाहि अश्विना शून्यतावती शून्यतावतीति शून्यतावती उवर्णं वकारेण परिगृह्णीयात्। उवर्ण यदि चेत् उवर्णेन पदस्य समाप्ति वर्तते यथा तव द्युम्नान्युत्तमानि सन्तु सन्तु इति सन्त्विति तो उकारम उवर्णम वकारेण यन संधि भवति। औकारम च न केवलम उकारम एव औकारम अपि वकारेण परिगृह्णीयात् यथा अभिखिञ्चाम्यसौ खिञ्चाम्यसौ इत्यत्र लोकितनि दधामि इति दधामि वकारेण परिगृह्णीयात्। अभिखिञ्चाम्यसौ असाविति असौ असावित्यसौ इत्यत्र किं भवति आवादिश असाविति असौ। ह्रस्व कंठ्योपधम विसर्जनीयान्तम अलिखितं विवृत्या। ह्रस्वकण्ठ्योपधम विसर्जनीयान्तम अलिखितं विवृत्या। विसर्जनीयान्तम ह्रस्वाकारोपधम लिखित संज्ञं वर्जयित्वा विवृत्या परिगृह्णीयात्। विवृतिः असन्धिः। ह्रस्वकण्ठस्वरः अकारः ह्रस्वकण्ठः ह्रस्व अकारः यदि पूर्वपदमस्ति तादृशस्य अलिखितस्य विसर्जनीयान्त पदस्य विवृतिरूपेण परिग्रहणं भवति परिगृह्णीयात्। यथा होता ज्येष्ठो अध्वरे खुय्ड्यः ईड्य इति द्यः ईड्य इति द्यः। दुदुहुर्णे अह्रायाः अह्राय इत्यह्रायाः अह्राय इत्यह्रायाः। तो अलिखितं किं विसर्जनीयं लिखितं असतश्च धियः असतश्च विवाह विवारिति विवाह विवाह वारिति वाह वारिति वाह। आवह आवरित्यावह इति समानर्चि इति लिखित संज्ञा। सुरुचो वेन आवह आवरित्यावह। अत्र विशेषेण ध्यानं दातव्यं। प्रथमे अध्याये लिखित संज्ञायाः कथनं वर्तते।
ऋफित् छात्रे विशेषेण ध्यानं दातव्यं यत् ऋफित् इत्यस्य प्रयोगः ऋफित् संज्ञा बहुभिः सूत्रैः भवति। बहुभिः सूत्रैः ऋफित् संज्ञा भवति। तस्मात् ऋफित् इत्यस्य अध्ययनं विशेषेण कर्तव्यं। UGC नेट मध्येपि यतोहि अनेकानि सूत्राणि सन्ति ऋफित् येन ऋफित् इति संज्ञा विधीयते। तस्मात् ऋफित् इत्यस्य अध्ययनं विशेषेण कर्तव्यम्। नो चेत् भवति क्लेशः। यतोहि प्रश्नः यदि चेत् प्रथमाध्यायात् तो विस्तृतः प्रश्नः भवति। यथा ऋफित् इत्यस्य परिचयो देयः, ऋफित् संज्ञायाः परिचयो देयः, कुत्र कुत्र ऋफित् संज्ञा भवति। तस्मात् तेषाम् अध्ययनम् अवश्यमेव कर्तव्यं। यत् विसर्जनीयो ऋफितः तो कुत्र भवति, कथं भवति, केन प्रकारेण भवति, एतेषाम् अध्ययनम् आवश्यकं। नो चेत् यतो अनेकानि सूत्राणि सन्ति येन सूत्रेण ऋफित् संज्ञा विधीयते। तस्मात् ऋफित् इति दीर्घकण्ठ्योपधं विसर्जनीयान्तम् एकारान्तम् ऐकारान्तं प्लुतं परिगृह्यं च। दीर्घकण्ठ्योपधं विसर्जनीयान्तम् एकारान्तम् ऐकारान्तं प्लुतं प्रगृह्यं च। दीर्घकण्ठस्वरः आकारः, दीर्घकण्ठस्वरः आकारः, ह्रस्वकण्ठस्वरः अकारः अ। पूर्व यदि पूर्वपदं पदस्य पूर्वभागे वर्तते तथा च तस्य विसर्जनीयान्तं पदं भवति। एकारान्तः ऐकारान्तः प्लुतः प्रगृह्यपदेन बिभ्रतिं परिग्रहणं कुर्यात्। अर्थात दीर्घ आकारोपधम, दीर्घ आकारोपधम विसर्जनीयान्तं च यत् पदं तद् विवृत्या परिगृह्णीयात्। विवृत्या इत्युक्ते असन्धिः, तत्र सन्धिर्न भवति। यथा एतानि पदानि विवृत्या परिगृह्णीयात्। दीर्घ कुत्र एकारान्तं ऐकारान्तं प्लुतं प्रगृह्यं च। यथा विसर्जनीयान्त दीर्घ विसर्जनीयान्तानाम् उदाहरणं यथा जतो जातो अरोचथः, अरोचथाः। तो अरोचथा इत्यरोचथाः, अरोचथा इत्यरोचथाः। एकारान्तं यथा मन्त्रं वोचिमाग्नये, मन्त्रं वोचिमाग्नये, अग्नय इत्यग्नये, अग्नय इत्यग्नये। ऐकारान्तं सूत्र एकारान्तं ऐकारान्तं च। उभाराधसः सहमादयध्यै, तो सहमादयध्येत मादयध्या इति मादयध्यै। प्लुतं यथा भुवनमाविवेशा, तो विवेशा इति विवेशा। प्रगृह्यं यथा अन्यन्या अन्यान्या वत्समुपधापयेते,
धापयेत इति धापयेत्। अनेन प्रकारेण दीर्घकण्ठ्योपधं विसर्जनीयान्तम् एकारान्तम् ऐकारान्तं प्लुतं परिगृह्यं च। दीर्घकण्ठ्योपधं विसर्जनीयान्तं पदं विवृत्या परिगृह्णीयात्। यथा जथो जाथो अरोचथाः अरोचथाः इत्यरोचथः विवृत्या परिगृह्णीयात्। अरोचथा इत्यरोचथाः इत्यत्र संधिः न भवति। नो चेत् अरोचथेति, परन्तु मध्ये विसर्गः लुप्तः, तस्मात् अरोचथा इत्यरोचथाः विवृत्य एकारान्तं ऐकारान्तं प्लुतं प्रगृह्यं च। सर्वेषाम् उदाहरणम् अत्र प्रदत्तं। प्लुतं यथा भुवनमाविवेशा। प्लुतम् इत्युक्ते किं? यत्र त्रिमात्रा भवति। एकमात्रा भवेत् ह्रस्व, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु प्लुतो ज्ञेयो व्यञ्जनं चार्धमात्रिकम्। व्यञ्जनम् आर्धमात्रिकं भवति। औकारान्तं चैके एके आचार्याः। औकारान्तं चैके एके आचार्याः सन्ति। ते वदन्ति यत् औकारान्त पदम् अपि विवृत्या परिगृह्णीयात्। परिगृह्णन्ति यथा अभिखिञ्चाम्यसौ, असावित्यसौ, असौ इत्यसौ। एके एकत्र संधिर्भवति, एकत्र न भवति। असा इत्यसौ, असावित्यसौ। एकारान्तम् एक शब्दः अत्र मुख्यार्थवचनं। यथा दधाम्यसौ, असा इत्यसौ। इदं कान्वमतम्। एके किं? माध्यम जिना देर न मा भूत। काण्वसंहितायाम् इति भवति। तेषां तु औकारं बकारेति बकारः। यथा निदधाम्यसौ, असावित्यसौ। भाव्युपध हृद विसर्जनीयान्तानि रेफेन। भाव्युपध हृद विसर्जनीयान्तानि रेफेन। भावी अकण्ठ्यो भावी। अकण्ठस्वरः भावी संज्ञकः भवति। यदि पूर्ववर्णे भवति चेत् उपधावर्णे यस्य एतादृशः विसर्जनीयान्तः शब्दः विसर्जनीयान्तं पदं यदि रिफिर्द विसर्जनीयान्तं पदं रेफेन परिगृह्णीयात्। अकण्ठ्यो भावी इति सूत्रं। भावी संज्ञा अकण्ठ्यो भावी। भावी उपधम हृद विसर्जनीयान्तं रिफिद विसर्जनीयान्तं च यत्पदं तद् रेफेन परिगृह्णीयात्। रेफेन यथा अग्निमीले पूर्वचित्तिन्नमोभिः। पूर्वचित्तिन्नमोभिः तन्नमोभिरिति नमःभिः। सध्यक्कः करिति कः। सतश्च जोनिमसतश्च विवः तवरिति वः। अकण्ठ्यो भावी। प्रथमान्तं तृतीयेन। प्रथमान्तं तृतीयेन। प्रथमान्तं तृतीयेन। प्रथम स्पर्शे समाप्तौ पदं तृतीय स्पर्शेन परिगृह्णीयात्। स्पर्श कार्योमावसाना स्पर्शाः व्यञ्जनानि स्पर्शवर्णाः विद्यन्ते।
प्रथमः क च ट तपाः तृतीयः प्रथमः क च ट तपाः प्रथमान्तं वर्गस्य प्रथम अक्षराणि क च ट त प एतानि पुनश्च तस्य वर्गाणां तृतीयं ग ज ड द ब इति वर्ग प्रथमान्तं पदं स्ववर्ग तृतीयेन वर्गेण परिगृह्णीयात्। यथा विश्वाद्वेखा गुंषि प्रामो मुग्ध्यस्मात् विश्वाद्वेखा गुंषि प्रामो मुग्ध्यस्मात् असमद्दित्यस्मात् असमत् प्रामो मुग्ध्यस्मात् असमत् असमत् इति पदं यदा वेष्ट्यते इति कारेण परिग्रहणं भवति तर्हि तकारस्य दकारः असमदित्यसमत् सममृतत्वमानाट सममृतत्वमानाट आनद्दित्यानाट आनद्दित्यानाट उत्तमान्तं उत्तमेन उत्तमान्तं वर्गाणाम् उत्तमानि अक्षराणि ग य ण न म पंचम वर्णाः पंचमाः ये वर्णाः वर्गाणां विद्यन्ते। समाप्तो पंचमं तेनैव वर्णेन पुनः परिग्रहणं स्यात्। उत्तमान्तं पदम् उत्तमेनैव परिगृह्णीयात्। उत्तमान्तं पदं यथा वर्ति रुद्रा नृपाजम्म नृपाजम्म नृपाजमिति नृपाजमिति नृपाजम्म नृपाजमिति नृपाजम्म उत्तमान्तं उत्तमेन परिगृह्णीयात्। अतिथिमिति मिथ्यातिथिम् अतिथिम् तेनैव वर्णेन तस्य परिग्रहणं भवति। न तत्र वर्णस्य नवीनस्य आगमः अथवा जस्त्वकरणं यथा तो प्रथमस्य तृतीयवर्णं तत्र जस्त्व भवति। अनेन प्रकारेण उत्तमान्तं उत्तमेन वृद्धं वृद्धिः वृद्धं वृद्धि इति सूत्रं वर्तते। यः खलु वैदिकः छात्रः अस्य ग्रन्थस्य सप्तमाध्यायस्य अध्ययनम् अनेन प्रकारेण करोति तस्य छात्रस्य वृद्धिर्जायते तस्य छात्रस्य कल्याणं भवति तस्य छात्रस्य श्रीवृद्धिर्भवति। तस्मात् तो ध्यानेन एतेषां ग्रन्थानां किंवा अध्यायानाम् अध्ययनम् अवश्यमेव कर्तव्यं येन छात्रस्य सम्यक् विकासः सम्भवति। तस्मात् तो वृद्धं वृद्धि इति सूत्रं ग्रंथकारेण तो अध्यायान्ते पठितम् इति सूत्रं पठितम्। अतः छात्रस्य कल्याणम् अवश्यमेव जायते। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम नमः शिवाय। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे नमः।